ॐ परमात्मने नमः अथ पञ्चदशोऽध्यायः पुरुषोत्तमयोगः श्रीभगवानुवाच ऊर्ध्व अश्वत्थं प्राहुरव्ययम् छन्दां सि यस्य पर्णानि यस्तं वेद स वेदविद अधश्चूर्ध्वं प्रसुतास्तस्य शाखा पुनः प्रवृद्धा विषयप्रवालः अधश्च मूलान्यनुशन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादी न च सम्प्रतिष्ठा अश्वत्थमेनम् सुविरूढमूलम् अशङ्गशास्त्रेण दृढेन चित्वा ततः पदम् तत्परिमार्गितव्यम् यस्मिन् गता निवर्तन्ति भवियः तमेव चाद्यं पुरुषम् प्रपद्ये यतः प्रवृत्ति प्रसुता पुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामः वन्देर्विमुक्ता सुखदुःखसङ्गी गच्छन्ति मूढा पदमप्ययम् तत् न तसयते शूर्य न शको न पालक यद्वा तम परम मा, मम मांशो जीवलोके जीवभूत सनातन मनंद्रिया प्रकृतिस्थान कर्षति शरीर यदवापनों यच्चाप्युत्क्रामतीश्वरः गृहीतैतानि संयाति वायुर्गन्धनिवाशयात् श्रोत्रं चक्ष्युः स्पर्शनं च रशनं धाणमेव च अधिष्ठायमनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनः शैनम् पश्यन्त्यत्मन्यवस्थितम् यतन्तोऽप्यकृतात्मानः नैनम् पश्यन्ति चेतसः यदादित्यगतम् तेजः जगत् भाषयतेक्षिलम् यश्चन्द्रमसि यच्चाग्नो तत्तेज्यो बिद्धि मामपम् गामविश्य च भूतानि धारयम्यहमोचसा उस्नामी चौषधि सर्वः सोम रसात्मकः अहम् वैश्वानरो भूत्वा प्राणिनाम् देहमाश्रितः प्राणपानसमायुक्तः पचार्म्यन्नम् चतुर्विधम् सर्वस्य चाहम् श्रुतिसन्निविष्ट मतः स्मृतिज्ञानपुमोहनम् च वेदैश्च सर्वे अहमेव वेद्यः वेदान्तकृद् वेद विदेह चाहम् वाविमौ पुरुषौ लोके शरश्चाक्षर एव च शरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्तुन्या परमात्मेत्युदाहृत यो लोकोत्रयमाविश्य विभर्त्यव्यय ईश्वर यस्मात् शरमतितोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोक्यभेदे च प्रथितः पुरुषोत्तम यो मामेवमसम्मूढः जानाति पुरुषोत्तमम् स सर्वविद्भजति माम् सर्वभावेन भारत इति गुह्यतमम् शास्त्रम् इदमुक्तम् मया न एतद् बुद्ध्वा स्यात् कृतकृत्यस्य भारत ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याय्यम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वषार्पपापेभ्यः मोक्षयिषामि मा शुचः हरि ॐ श्री मुरघ्य नमः